नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः संघाय च पशुपतये च नमः उग्राय च भीमाय च नमो वधाय च दूरे वधाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो अधिकेतेभ्यो नमस्काराय नमः संभवे च मयो भवे नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः नित्याय च पूज्याय च नमः पार्याय च भार्याय च नमः दोत्तरणाय च नमः आधार्याय च नमः सत्याय च वेण्याय च नमः त्रिगत्याय च प्रभाज्याय च नमः हिरण्याय च प्रभज्याय च नमः किकुञ्जलाय च क्षेणाय नमः कवर्धने च पुलस्तये च